वन्दे वाड्मनसातीतं निर्गुणं सगुणं गुरुं दत्तमात्रेयमानन्दकन्दं भक्तेष्टपूरकं नमामि सततं दत्तम् औदुम्बरनिवासिनं यतीन्द्ररूपं च सदा निजानन्दप्रबोधनं कृष्णाय दग्रे भुवनेशानि विद्यानिधिस्तथा औदुम्बराः कल्पवृक्षाः सर्वतः सुखदा सदा भक्तबृन्दान् दर्शनतः पुरुषार्थचतुष्टयं ददाति भगवान् भूमा सच्चिदानन्दविग्रहः जागर्तिगुप्तरूपेण गोप्ता ध्यानसमाधितः ब्रह्मबृन्दं ब्रह्मसुखं ददाति समदृष्टितः कृष्णा तृष्णा हरा यत्र सुखदा भुवनेश्वरी यत्र मोक्षदराड्दत्तपादुका तां नमाम्यहं पादुकारूपि यतिराट् श्रीनृसिंहसरस्वती राजते राजराजश्री दत्तश्रीपादवल्लभः नमामि गुरुमूर्ते तं तापत्रयहरं हरिम् आनन्दमयमात्मानं नवभक्त्या सुखप्रदं करवीरस्थविदुषमूढपुत्रं विनिन्दितं छिन्नजिह्वं बुधं चक्रे तद्वन्मयि कृपां कुरु इति श्रीमत्परमहंस परिव्राजकाचार्य श्रीवासुदेवानन्दसरस्वती विरचितम् औदुम्बरपादुकास्तोत्रं सम्पूर्णम्।